प्रफुल्लकञ्जलोचनम् मदादिदोषमोचनम् प्रलम्बबाहुविक्रमम् प्रभो प्रमेय वैभवम् निषङ्गचापसायकम् धरम् त्रिलोकनायकम् दिनेशवंशमण्डनम् महेश चापखण्डनम् मुनीन्द्र सन्तरञ्जनम् सुरारिवृन्दभञ्जनम् मनोजवैरिवन्दितम् अजादिदेवसेवितम् विशुद्धबोधविग्रहम् समस्तदूषणावहम् नमामि इन्दिरापतिम् सुखाकरम् सताम् गतिम् भजे सशक्तिसानुजम् सचीपते प्रियानुजम् त्वदङ्घ्रिमूलये नरा भजन्ति हीनमत्सरा पतन्ति नो भवार्णवे वितर्कवीति सङ्कुले विविक्तवासिनः सदा भजन्ति मुक्तये मुदा निरस्य इन्द्रियादिकम् प्रयान्ति ते गतिम् तमेकमद्भुतम् प्रभुम् निरीहमीश्वरम् विभुम् जगद्गुरुम् च शाश्वतम् तुरीयमेव केवलम् भजामि भाववल्लभम् कुयोगिनाम् सुदुर्लभम् स्वभक्तकल्पपादपम् समम् सुसेव्यम् अनूपरूपभूपतिम् नतोऽहमुर्विजापतिम् प्रसीद मे नमामि ते पदाब्जभक्ति देहि मे पठन्ति ये स्तवम् इदम् नराधरेण ते पदम् व्रजन्ति नात्र त्वदीयभक्तिसंयुताः। ॐ राजाधिराजाय प्रसय्यसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यम् भोज्यम् स्वाराज्यम् वैराज्यम् पारमेष्ठ्यम् राज्यम् महाराज्यमाधिपत्यमयम् समन्तपर्यायैः स्यात् सार्वभौमः सार्वायुषान्तादापरार्धात् पृथिव्यैः समुद्रपर्यन्ताय एकराडिति तदप्येष श्लोको भिगीतो मरुतः परिवेष्टारो मरुत्तस्यावसङ्गृहे आवीक्षितस्य कामप्रेर्विश्वे देवा सभासद इति। पिशवातश्चक्षुरोतपिशवातो मुख पिशवातो बाहुरोतपिशवातस्पात सम्बाहुयान्धामातीतं पातुतरैर्दिया भूमिज।